सीतापदे राम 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 सीतापदे राम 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 श्री राम नाम संकीर्तन की जय। गोपिका जीवन स्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम। हर नम पार्वती पति हर महादेवा सिद्धिविनायक स्वामी की जय। आंजनेय स्वामी की जय। सद्गुरु महाराज की जय। सकल साधु मंडल की जय। श्री प्रेमी सद्गुरु महाराज की जय। प्रह्लाद नारद पराशर पुंडरीक व्यास अम्बरीश शुक शौनक भीष्मदाल्भ्यान् रुक्मांगद अर्जुन वसिष्ठ विभीषण आदि पुण्यादिमान परम बहरान फलामि। सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्र पर ब्रह्मणे नमः। ஸ்ரீபதியான சீதாராமுடைய பூர்ண அனுகிரக விசேஷத்தினால் நடந்து வரக்கூடிய இந்த ஸ்ரீமத் பாகவதம் சப்தாக யஜ்ஞம் பாராயணம் பண்ணலாம். ஸ்ரீமத் பாகவதம் மகாத்மியம். ஸ்ரீமத் பாகவதம் மகாத்மியம் வந்து பத்ம புராணத்தில் சொல்லக்கூடிய பாகவத மகாத்மியம். அதுக்கு முன்னாடி தியான ஸ்லோகம் சொல்லிட்டு பாராயணம் பண்ணலாம். ஓம் நமோ பகவதே வாசுதேவாய. ஓம் நமோ பகவதே வாசுதேவாய. ஓம் நமோ பகவதே வாசுதேவாய. ஓம் நமோ நாராயணாய. ஓம் நமோ நாராயணாய. ஓம் நமோ நாராயணாய. शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. भाग्यसद्यः सुमनसः सर्वार्थानाम् उपक्रमे यं नत्वा कृतकृत्यः स्युः नमामि गजाननं दोर्भिर्युक्तः चतुर्भिः स्फटिकमणिम् अयमक्षमाणां तथान हस्तेन इहेन पद्मं सितमपि च सुखं पुस्तकं चापरेण वासां कुन्तेन शङ्खस्फटिकमणिनिभा भासमान असमान सामे वाक्तेव देयं निवसद् वदने सर्पदा सुप्रसन्न पूजन्तं राम रामेदि मधुरं मधुराक्षरम् आरुह्य कविताशाखमन्ते वाल्मीकि कोकिलं जन्मात्यस्य यदो अन्वयात् इतरतश्च अर्थेषु विज्ञस्मराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूर्यः तेजोवानिमृतां यदा विनिमयः यत्र त्रिसर्गं मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं वरं धीमहि धर्मप्रोजितकैतव अत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवम् अत्र वस्तु शिवदं तापत्रय उन्मूलनं श्रीमद्भागवते महामणिकृते किं वा परैरीश्वरः सत्यो हृदि अवरुध्यते अत्र कतिभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्कलितं फलं शुभमुखाद् अमृतद्रवसंयुतं पिबद भागवतं रसमालयं मुहुरहो रसिका भुविभावगाः यं प्रव्रजन्तमनुभेदम् अभेदकृत्यं त्वयिवायनो विरहगादर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वबोधहृदयं मुनिमानतस्मै यस्मानुभावम् अखिलश्रुतिसारम् एकम् अध्यात्मदीपम् अदितिदर्शतं तमोन्तं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनिनाम्. नारायणं नमस्कृत्य नरं चैव नरोत्तमं नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयम् उदीरयेत्. कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविन्दाय नमो नमः. नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजांग्रये. कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः. नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परं. गोपिका जीवनस्मरणं गोविन्द गोविन्द. सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्र परब्रह्मणे नमः. जय जानिकांत स्मरण जय जय राम राम. आंजनेय स्वामी की जय. श्री प्रेमी सद्गुरु महाराज की जय. सकल साधु मंडल की जय. ஸ்ரீபதியான சீதாராமுடைய பூர்ண அனுகிரக விசேஷத்தினால் இப்போ நடந்து வரக்கூடிய இந்த சிவன் யஜ்ஞத்தில் இந்த ஸ்ரீமத் பாகவதம் மூலப்பாராயண யஜ்ஞத்தில் சப்தாக யஜ்ஞத்தில் நம்ம பாகவதம் மகாத்மியம் வந்து பத்ம புராணத்தில் 6 அத்தியாயங்கள் சொல்லப்பட்டிருக்கிறது. அந்த பத்ம புராணத்தில் உள்ள 6 அத்தியாயங்கள் நம்ம இப்போ பாராயணம் பண்ணலாம். முதல் அத்தியாயம் ஓம் நமோ பகவதே வாசுதேவாய ஸ்ரீமத் பாகவத மகாத்மியம்.
कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं त्वयिबायनं वन्दे कृष्णं वन्दे प्रदासुदम् अथ प्रथमोऽध्यायः सच्चिदानन्तरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। यं प्रव्रजन्तम् अनुपेदम् अपेदकृत्यं त्वयिबायनो विरहकादर आजिहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वबोधहृदयं मुनिम् आनतोऽस्मि नैमिषसूतमासीनम् अभिवाद्य महामतिं कदा मृदरसास्वाद कुशलः शौनकः प्रवृत्त शौनक उवाच अज्ञानत्वान्तविध्वंसकोटिसूर्यसमप्रभ सूदाख्याहि कदा सारं मम कर्णरसायनं भक्तिज्ञानविरागाप्तो विवेको वर्तते महान् मायामोहनिरासश्च वैष्णविः क्रियते कथम् इह घोरे खलो प्रायो जीवश्चासुरतां गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणम् शोधने किं परायणम् शोधने किं परायणम् भक्तिज्ञानविरागाप्तो विवेको वर्तते महान् मायामोहनिरासश्च वैष्णविः क्रियते कथम् इह घोरे कलो प्रायो जीवश्चासुरतां गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणं श्रेयसां यद्भवेश्श्रेयः पावनानां च पावनं कृष्णप्राप्तिकरं सस्वत् साधनं तत्पदाधुना चिन्तामणिर्लोकसुखं सुरत्रुः स्वर्गसम्पदं प्रयच्छति गुरुप्रीतो वैकुण्ठं यो हि दुर्लभं सुदवाच प्रीतिशौनकचित्तेते ह्यदो वश्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं भक्तियोगवर्तनं यश्च कृष्णसन्तोषहेतुकं तदहं ते अभिधास्यामि सावधानदयाशुन कालव्याळमुखक्रासत्रासनिर्नाशहेतवे श्रीमद्भागवतं शास्त्रं खलु कीरेण भाषितम् एतस्मात् अपरं किञ्चित् मनःशुद्ध्यै न विद्यते जन्मान्तरे भवेत् पुण्यं तथा भागवतं लभेत् परीक्षिते कथां वक्तुं सभायां संस्थिते सुखे सुधा कुम्भं गृहीत्वैव देवास्तत्र समागमन् सुखं नत्वा वदन् सर्वे स्वकार्यकुशलासुराः कदा सुधां प्रयच्छस्व गृहीत्वैव सुधामिमं ये भम्बिनिमये जाते सुधाराज्ञा प्रपीयतां प्रपास्याम वयं सर्वे श्रीमद्भागवतामृतं क्व सुधा क्व कदा लोके क्व काच क्व मणिर्महान् ब्रह्मराद विचार्यैवं तथा देवान् जहासः अभक्स्तांस्तां च विज्ञाय न ततौ स कथामृतं श्रीमद्भागवती वार्ता सुराणामपि दुर्लभा राज्यमोक्षं तथा वीक्ष्य पुरादादपि विस्मितः सत्यलोके तुलां बद्ध्वा तोलयत्साधनाञ्जः लघुन्यन्यानि जातानि गौरवेण इदं महत् तदा ऋषिगणाः सर्वे विस्मयं परमं ययुः मेणिरे भगवद्रूपं शास्त्रं भागवतं खलु पठनात् श्रवणात् सत्यवैकुण्ठफलदायकं शब्दाहेन श्रुतं सैदत् सर्वदा मुक्तिदायकं सनकाद्यैः पुरा प्रोक्तं नारदाय दयापरिः यद्यपि ब्रह्मसम्बन्धात् श्रुतमेतत् सुदर्शिना शब्दः श्रवणविधिः कुमारस्तस्य भाषितः शौनकोवाच लोकविग्रहमुक्तस्य नारदस्य अस्तरस्य च विधिश्रवे कुतप्रीतिः संयोगः कुत्रतैः सह सुदोवाच अथ ते कीर्तयिष्यामि भक्तियुक्तं कथानकं सुखेन मम यत् प्रोक्तं रहस्यं विचार्य च एकदा हि विशालायां सत्पार ऋषयो अमलः सत्सङ्गात्वं समायात तत्रशुस्तत्र नारदं कुमारौचुः कथं ब्रह्मन्दीनमुखः कुतश्चिन्तातुरो भवन् द्वरितं गम्यते कुत्र कुतश्चाहमनं तव इदानीं शून्यचित्तोऽसि कथमित्तो यथा जनः तवेदमुक्तसङ्गस्य नोचितं वदकारणं नारदोवाच अहं तु पृथिवीं यादो ज्ञात्वा सर्वोत्तममिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादिषु तीर्थेषु भ्रममाण इतस्ततः नावश्यं कुत्रचित् चर्म मनसन्तोषकारकं कलिना अधर्ममित्रेण धरेयं बाधिताधुना सत्यं नास्ति तव शौचं दयादानं न विद्यते उदरं वरुणो जीवा वराहः कूढभाषिणः मन्ता सुमन्तमदयो मन्दवाक्य हि उपत्रुताः पाखण्डनिरता सन्तो विरक्ता स परिग्रहः गरुणे प्रबुधा गेहे श्यालुघो बुद्धिदायकः अन्या विक्रयिनो लोपात् तम्बदीनां च कल्कनम् आश्रम यवनैरुत्ताः तीर्थानि सरितस्तथा देवता यतनान्यत्र दृष्टे नष्टानि भूरिशः न योगिनैव सिद्धो वा न ज्ञानि सत्कुर्यो नरः कलिदावु अनलेनाद्य साधनं भस्मदां कथम् अट्टशूलाचलपदः शिवशूलात्विजादयः कामिन्यः केशशूलिन्यः सम्भवन्ति कलाभिः एवं पश्यन् कले दोषान् पर्यटन् अवनिमहं यामनं तलमापन्नः यत्र लीला हरेरबुद्धि
तत्राश्चर्यं मया दृष्टं सूयदां तन्मुनीश्वरः एका तु तरणे तत्र निषण्णा खिन्न मानसा वृत्तदौ पतितौ पार्श्वे निःश्वसन्तमचेतनं शुश्रूषन्ति प्रभोषन्ति निरुदिच्छ दयोपरः शुश्रूषन्ति प्रभोषन्ति शुश्रूषन्ति प्रबोधन्ति रुदिच्छ शुश्रूषन्ति प्रबोधन्ति रुदिच्छ तयोपरः दशदिक्षु निरीक्षन्ति रक्षितार निजं बभुः युज्यमाण सदस्त्रीभिः बोध्यमाण मुहुर्मुहुः दृष्ट्वा दूरात् कदः सोऽहं कौतुकेन ततन्तिकं मां दृष्ट्वा चोत्थिता बाला विह्वला च प्रवित्वचः बालुवाच भो वसादक्षणं दिष्टमच्चिन्तामपि नाशय दर्शनं तपलोकस्य सर्वदा अगहरं परं बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा वाक्यं भवेद्भूरि भवदो दर्शनं तदा नारदवाच कासित्वं काविमोचेम नार्य कापद्मलोचनः वददेव सविस्तारं स्वस्य दुःखस्य कारणं बालुवाच अहं भक्तिरिधिख्यात इमौ मे तनयो मदौ ज्ञानवैराग्यनामानो कालयोग्येन जज्जरौ अङ्गात्य सरितश्चेम मत्स्यवार्तं समागतः अदापि न च मे श्रयः सेविताया सुरैरपि इदानीं शृणुमत्पार्तां सच्चित्तस्त्वं तबोधन वार्ता मे विरताप्यस्ति तां श्रुत्वा सुगमावह उद्बन्ना द्रविडे साकं वृत्तिं कर्णाटके कदा क्वचिन् महाराष्ट्रे गुज्जरे जीर्णतां कदा तत्र घोर खलेर्योगात् प्राणघण्टिः सुखण्डिताङ्गगा दुर्बलाहं चिरं जादा उत्प्राप्यं सखमन्ततां वृन्दावनं पुनः प्राप्य नवीनेव स्वरूपिणि जादाहं युवती सम्यक् पृष्ठरूपात् साम्प्रतं इमौ सहितावत्र सुधौ मे कृष्यते श्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरडत्वं समायादो देन दुःखेन दुःखिता साहं तु तरणे कस्मात् सुधौ वृत्तौ इमौ कुतः प्रयाणं सकचारित्वात् त्वैपरीत्यं कुतस्थितं घटते झरडा मादा तरुणौ तनयाभिधि अद शोचामि चात्मानं विस्मयाविष्टमानसा अदयोगनिधे धीमन् कारणं छात्र किं भवेत् नारदवाच ज्ञानेनात्मनि पश्यामि तद् सर्वमेतद् दवाणिके न विषादस्त्वया कार्य हरिशन्ते करिष्यति सुदुवाच क्षणमात्रेण तज्ञात्वा वाक्यमोचे मुनीश्वरः नारदवाच शृणस्वावहिता बाले युगोऽयं दारुणकलिः देनलुप्त सदाचार योगमार्गस्तवांसि च जना अकासुरायन्ते शाट्यदुष्कर्मकारिणः इह सन्तो विषीदन्ते प्रहुष्यन्ति हि असातवः धत्ते धैर्यं तु यो धीमान् स धीरपण्डित अथवा अस्पृश्य अणवलोक्येयं शेषभारगरीतरा वर्षे क्रमज्जात मङ्गलं न विदृश्यते नत्वामपि सुते साहं कोऽपि पश्यति साम्प्रतम् अपेक्षिता अनुरागन्तेन जजरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरणि न वा धन्यं वृन्दावनं तेन भक्तिं नृत्यति यत्र च अत्रैव गाहगा भावान् न जरामपि मुञ्चतः किञ्चित् आत्मसुखेनेह प्रसिद्धिर्मन्यते अनयोः भक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो हि असुचिकलिः प्रवृत्ते तु खलु सर्वसारः कुत्र गतो महान् करुणाबलेन हरिणा अप्यधर्म कथमीक्ष्यते इमं मे संशयं चिन्ते त्वत्वाचा सुखितास्म्यहं नारदवाच यदि पृष्ठत्वया बाले प्रेमदश्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कस्मलं ते गमिष्यति यदा मोहन्त भगवान् अस्मां त्यक्त्वा स्वपदं गतः तद्दिनर्कलिरायाधः सर्वसाधनबाधकः पृष्ठजक्वचिके राज्ञा दीनवश्चरणं गतः न मया मारणीयो अयं सारङ्ग इव सारभुक् यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभते सम्यक् खलु केशवकीर्तनात् एकाकारं खलिं दृष्ट्वा सारवत् सारणीरसं कृष्णदाद स्थापितवान् खलिजानां सुखाय च उघर्माचरणाचारः सर्वदा निर्गतवादना पदार्थ संस्थिता भूमौ बीजहीना स्तुषा यदा विप्रर्बाहवती वार्ता गेहे जने हारिदा कणलोपेन कथासारस्तदोगतः अत्युक्रभूरिघर्माणो नास्तिका रौरवा जनः ते वितिष्ठन्ति तीर्थेषु तीर्थसारस्तदोगतः कामक्रोधमहालोभदृष्णा व्याकुलचेतसः ते वितिष्ठन्ति तपसि तपस्सारस्तदोगतः मनसश्च अजियालोभात् तम्बात् पाखण्डसंशयात् सहस्रान्नप्यसनाश्चैव ध्यानयोगफलं कथं पंडितास्तु खलत्रेण रमन्ते महिषा इव पुत्रस्योत्पादने दक्ष अदक्षमुक्तिसाधने न हि वैष्णवदा कुत्र सम्प्रदायो पुरत्सरा एवं प्रलयदां प्राप्तवस्तुसारस्थले स्थले अयं तु युगधर्मो हि वर्तते कस्य दूषणम् अधस्तु पुण्डरीकाक्षः सखदे निकटे स्थितः सुदवाच यदि तत्वचनं श्रुत्वा विस्मयं परमं गदा भक्तिरोच वचो भूयः श्रूयतां तश्च शौनक भक्तिर्वाच श्रेष्ठत्वं हि धन्योऽसि मद्वाक्येन समागतः साधनं दर्शनं लोके सर्वसिद्धिकरं परं जयति जगति मायां यस्यकायादवस्ते वचनरचनं येघं केवलं च आहलय्य ध्रुवपदमपि आदो यत्कृपादो ध्रुव अयं सकलकुशलपात्रं ब्रह्मपुत्रं नदास्मि। इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये भक्तिनारद समागमो नाम प्रथमोऽध्यायः। श्रीहरे नमः शरणं
गोपिका जीवनस्मरण गोविंद गोविंद। जय जानकांत स्वामी जय जय राम राम आंजनेय स्वामी की जय। श्री प्रेमकेंद्र सद्गुरु महाराज की जय। आदित्य अध्याय नारदवाच वृता खेदय से बाले अहो चिंता दुरा कथम श्रीकृष्ण चरणां भोजम स्मर दुःखं कमिष्यति द्रौपदीच्च परित्राद येन कौरवकस्मलात् पालिता गोपसुन्दर्यः स कृष्णक्वापिनो गतः त्वं तु भक्तिप्रिया तस्य सततं प्राणुदाधिका त्वया हुतस्तु भगवान् यादिने च गृहेष्वपि सत्यादित्रयुगे बोधवैराग्यमुक्तिसाधकौ कलौ तु केवला भक्तिः ब्रह्मसायुज्यकारिणी यदि निश्चित्य शत्रुभः शत्रुभां त्वां ससर्जः परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभां मत्पाञ्जलिं त्वया पृष्टं किं करोमीति चैकदा त्वां तदा आज्ञापयत् कृष्ण मद्भक्तान् पोषयति च अङ्गीकृतं त्वया तत्त्वे प्रसन्नाभूत् हरिस्तदा मुक्तिं दासीं तदोदुप्यं ज्ञानवैराग्यकापिमौ पोषणं स्वेन रूपेण वैकुण्ठ्यत्वं करोषि च भूमभक्तविभूषाय छायारूपं त्वया कृतम् मुक्तिं ज्ञानं विरक्तं च सहकृत्वा कदाभिः कदादित्वापरस्यान्तं महानन्तेन संस्थिता खलो मुक्तिः क्षयं प्राप्ता पाखण्डमयपीडिता त्वदाज्ञया गदा शीघ्रं वैकुण्ठं पुनरेव सा स्मृता त्वयापि छात्रैव मुक्तिरायादि च पुत्रीकृत्य त्वयैमुच्य पार्श्वे तस्यैव रक्षितौ विवेक्षाद खलु मन्तो वृत्तौ जादौ सुधौ तव कदापि चिन्तां मुञ्चत्वम् उपायं चिन्तयाम्यहं कलिना सदृशो कोऽपि विभो नास्ति वरानने तस्मिंस्तां स्थापयिष्यामि गेहे गेहे जने जने अन्यधर्मान् तिरस्कृत्य पुरस्कृत्य महोत्सवान् तथा नाहं हरे दासो लोके त्वां न प्रवर्तये तदन्विताश्च ये जीवा भविष्यन्ति कलाभिः आविना अभिगमिष्यन्ति निर्भयं कृष्णमन्दिरं येषां चित्ते वसद्भक्तिः सर्वदा प्रेमरूपिणी अदे पश्यन्ति कीनाशं स्वप्ने अप्रामलमूर्तयः न प्रेतो न पिशाचो वा राक्षसो वा असुरो अपि वा भक्तियुक्तमनस्काणां स्पर्शनेन प्रभुर्भवेत् न दभोभिर्न वेदश्च न ज्ञानेनापि कर्मणा हरिः सात्यते भक्त्या प्रमाणं तत्र गोपिकाः दृढं जन्म सहर्षेण भक्तो प्रीतिः जायते खलो भक्तिः भक्त्या कृष्णपुरस्थितः भक्तिद्रोहकरा ये च ते निषीदन्ति जगत्त्रये दुर्वासदुःखमावन्नः पुरा भक्तविणिन्तकः अलं प्रतिर् अलं तीर्थैः अलं योगिरलं अघैः अलं ज्ञानकदालाभिः भक्तिर्यैकैव मुक्तिदा सुदुवाच यदि नारदनिर्णीतं स्वमाहात्म्यं यशं यशा सर्वाङ्गपुष्टसंयुक्ता नारदं वाक्यमब्रवीत् भक्तिरुवाच अहो नारदतन्योऽसि प्रीतिश्च मयि निश्चला न कदाचित् विमुञ्चामि चित्ते स्थास्यामि सर्वदा कृपारुणात् त्वया स्वादमद्बाधात् वंशिताक्षणात् पुत्रयोश्चेदना नास्ति ततो बोधय सुदुवाच तस्य वचत् समाकर्ण्य कारुण्यं नारदगतः तयोर्बोधनम् आरेभे कराग्रेण विमर्तयन् मुखं संयोज्य कर्णान्ते शब्दमुच्चैः समुच्चरन् ज्ञानप्रबुध्यतां शीघ्रं रे वैराग्यप्रबुध्यतां वेदान्तवेदकोशश्च गीतापाणिर्मुहुर्मुहुः बोध्यमाणौ तदा तेन कथञ्चित् चोत्थितौ बलात् नेत्र अणबलोहन्तौ जृम्बन्तौ साळसावुभौ भगवत्परितौ प्रायः शुष्ककाष्ठसमाङ्ककौ शुश्रामदौ निरीक्षैव पुनस्पापपरायणौ ऋषिचिन्तापरो जातः किं विधेयमयेति च अहो निद्रा कथं यादि वृत्तत्वं च महत्तरं चिन्तयन्निति गोविन्दं स्मारयामास भार्गव व्योमवाणी तदैवापुन्मा ऋषे गीत्यतामिति उद्यमसफलस्ते अयम भविष्यति न संशयः एतदर्थं तु सत्कर्म सुरक्षेत्वं समाचर तत्ते कर्मापि दास्यन्ति साधवः साधुभूषणः सत्कर्मणि कृते तस्मिन् सनिद्रा वृत्तदानयोः गमिष्यति क्षणात् भक्तिः सर्वदा प्रसरिष्यति इत्याकाशवचः स्पष्टं तत्सर्वैरविश्रुतं नारद विस्मयं लेपे नेदं ज्ञातमिति ब्रुवन् नारदवाच अनया आकाशवाण्यापि गोप्यत्वेन निरूपितं किं वा तत्साधनं खाद्यं येन खाद्यं भवेत् तयोः क्व भविष्यन्ति सन्दस्ते कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं यदुक्तं व्योमपाशया सुदुवाच तत्रत्पापपि संस्थाप्य निर्गतो नारदमुनिः तीर्थं विनिष्क्रम्य पृच्छन्मार्गे मुनीश्वरान् वृत्तान्तश्रूयते सर्वैः किञ्चिन्निश्चित्य नोच्यते असात्यं केचन प्रोच्यदुज्ञेयमिति चापरे मुखे बोधास्ततान् येतु कियन्तस्तु पलायिताः आह गौरवमहानसित्रत्रैलोक्य विस्मयावहः वेदवेदान्तकोशश्च गीतापाणिर्विबोधितं भक्तिज्ञानविराहाणं नोददृष्टत्रिखं यथा उपायनापुरस्तीति कर्णे अजपञ्चणः योगिना नारदेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुमितरैः मानुषैः एवं ऋषिगणैः पृष्टैर्निर्णयोक्तुं दुरासदं चिन्तादुरः सोद बदरिवनमागतः तपश्चरामि छात्रैः ततत्त्वं कृतनिश्चयः
तावत् तदृष्टपुरतः सनकादिमुनीश्वरान् कोडिसूर्य समाभासन् उवाच मुनिसत्तमः नारदोवाच इदानीं भूरिवाक्येन भवद्भिः सङ्गमाभवत् कुमार प्रवदां शीघ्रं कृपां कृत्वा ममोपरि भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुतः पञ्चहायिनः संयुक्तः पूर्वेषामपि पूर्वजः सदा वैकुण्ठनिलय हरिकीर्तनतत्पराः लीलामृतरसोन्मत्ताः कदा मात्रैः जीविनः हरिशरणं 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 एवं हि नित्यं येषां मुखे वचः अधकालसमादिष्टा जरायुष्मन्न बाधते येषां पुरुभङ्गमात्रेण द्वारपालो हरे पुरा भूमौ निवेदितौ सत्ये यत्कृपादपुरं कदौ अहोपाक्यस्मिन् योगेन दर्शनं भवदामिह अनुग्रहस्तु कर्तव्य मयि तेन दयापरैः अशरीरखिलोक्तं यत् किं साधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रप्रवन्तसविस्तरं भक्तिज्ञानविरागाणां सुखमुत्पद्यते कथं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः कुमारावुचुः मा चिन्तां कुरु देवर्षे हर्षञ्चित्ते समावह उपाय सुखसत्यत्र वर्तते पूर्व एव हि अहो नारदतन्योऽसि विरक्तानां शिरोमणिः सदा श्रीकृष्णदासानाम् अग्रणिर्योगभास्करः तयि चित्रं न मन्तव्यं भक्त्यर्थमनुवर्तिनि घटते कृष्णदासस्य भक्ति संस्थापना सदा ऋषिभिर्बहवो लोके पन्थान् प्रकटीकृतः समसात्यास्य ते सर्वे प्राय स्वर्गफलप्रदाः वैकुण्ठसाधकः पन्थः सदुगोप्यो हि वर्तते तस्योपदेष्टपुरुषः प्रायो वाक्येन लप्यते सत्कर्मदपनिर्दिष्टं व्योमवाचत् सद्यत्पुरा तदुच्यते शुनस्पात्य स्थिरचित्तः प्रसन्नतिः रवियज्ञास्तवो यज्ञ योगयज्ञास्तथा परे स्वाध्याय ज्ञानयज्ञाश्च देदुकर्म विसूचकाः सत्कर्मसूचको नूनं ज्ञानयज्ञस्मृतोपदिः श्रीमद्भागवतालाभः सद्गीतसुखादिभिः भक्तिज्ञानविरागाणं तद्घोषेण बलं महत् रजिष्यति त्वया कष्टं सुखं भक्तिर्भविष्यति प्रलयं हि गमिष्यन्ति श्रीमद्भागवतत्वनेः हरेद्वशा इमे सर्वे सिंहसप्तमृगा इव ज्ञानवैराग्यसंयुक्ता भक्तिः प्रेम सरसावः प्रतिगेहं प्रतिजनं तदक्रीडं करिष्यति नारदोवाच वेदवेदान्तकोशश्च गीतापाठिः प्रबोधितं भक्तिज्ञानविरागाणं नोदृष्टत्रिकं यदा श्रीमद्भागवतालाभात् तत्कथं बोधयिष्यति तत्कदा सुत्तु वेदार्थः श्लोके श्लोके पदे पदे चिन्तन्तु संशयं ह्येनं भवन्तः अमोघदर्शनाः विलम्बनात्र कर्तव्यः शरणागतवत्सलाः कुमारावुचुः वेदोपनिषदां सारात् जादा बाहुबली कदा अत्युत्तमा तदो बाधे पृथक्बोधा फलाकृतिः आमलाक्रां रसश्रेष्ठन्नास्तेन स्पात्यते यदा स भूयं सम्पृथक्बोधः फले विश्वमनोहरः यदा दक्ते स्थितं सद्भिः न स्वादयोपकल्पते पृथक्बोधं हि तद्गद्यं देवानां रसवत्तनं यक्षुणामपि मत्यान्तं षड्गरा व्याप्य तिष्ठति पृथक्बोधा चसामिष्ट तदा बाहुबली कदा इदं बाहुवदं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितं वेदान्तवेदसुस्नादे गीताय अभिकर्तरे परिदापवदि व्यासे मुह्यति अज्ञानसागरे तदा त्वया पुरा प्रोक्तं चतुश्लोकसमन्वितं तदीयश्रवणात् सत्यो निर्बाधो बादरायणः तत्र ते विस्मयकेन यत् प्रश्नकरो भवान् श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशनं नारदोवाच यद्दर्शनं च विनिहन्त्य अशुभानि सत्यः श्रेयस्तनोति भवदुःखदवार्तिदानं निःशेषशेषमुखगीतकथैकबाणाः प्रेमप्रकाशकृतये शरणं गतोऽस्मि नारदोवाच यद्दर्शनं च विनिहन्त्य अशुभानि सत्यः श्रेयस्तनोति भवदुःखदवार्तिदानं निःशेषशेषमुखगीतकथैकबाणाः प्रेमप्रकाशकृतये शरणं गतोऽस्मि भाक्योदयेन बहुजन्मसमर्चितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोहमतान्तकार नाशं विदाय हि तदो उदयदे विवेगः इति श्रीमद्भागवते इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये कुमारनारदसंवादो नाम द्वितीयोऽध्यायः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ तृतीयोऽध्यायः। नारदोवाच ज्ञानयज्ञं करिष्यामि सुखशास्त्रकथोज्ज्वलं भक्तिज्ञानविरागाणां स्थापनार्थं प्रयत्नतः कुत्र कार्यो मया यज्ञः स्थलं तत्पार्श्वतामिह महिमा सुखशास्त्रस्य वक्तव्यवेदपारकैः क्रियद्विदिवसैः श्राव्यः श्रीमद्भागवती कथा कोविदस्तत्र कर्तव्यो ममेदं भ्रुवदाम्यतः। कुमारावुचुः शृणु नारद वक्ष्यामि विनम्राय विवेकिने गङ्गात्पारसमीपे तु तडमानन्तं नामकं नानाऋषिगणैर्जुष्टं स्वदेवसिद्धनिषेवितं नानाधरुरदाकीर्णं नवकोमलबालकं रम्यं एकान्तदेशस्थं हेमपद्मसुसौरभं यत्समीपस्थजीवाणभैरं चेतसि न स्थितं ज्ञानयज्ञस्त्वया तत्र कर्तव्यस्य प्रयत्नतः अपूर्वरसरूपाच्च कदा तत्र भविष्यति पुरस्तं निर्बलं चैव जराचिर्न कलेवरं तत्त्वयं च पुरस्कृत्य भक्तिस्तत्र गमिष्यति
यत्र बाहवदी वार्ता तत्र भक्त्यादिकं प्रचेत् कदा सप्तं समाकर्ण्य तत्रिकं तरुणायते सुदुवाच एवमुक्त्वा कुमारास्ते नारदेन समं ततः गंगातटं समाचक्मुः कदा बाणाय सत्परः यादा यादा स्थलं ते तु तदा कोलाहलोऽप्यभूत् भूलोके देवलोके च ब्रह्मलोके तदैव च श्रीबाहवतपीयूष पाणाय रसलम्बडः तावन्ताप्यायुः सर्वे प्रथमं ये च वैष्णवः बृहुर्वसिष्ठश्रवणश्च गौतमो मेधातिथिदेवरादो रामस्तदा घातिसुतश्च शाकुलो बृहन्तपुत्रात्रिज पिप्पलादाः योगेश्वरव्यासपराशरौ च छायाशुकजाजुर्विजक्ष्णुमुख्याः सर्वेऽप्यमे मुनिगणः सहपुत्रशिष्याः शास्त्रिभिरायुरादिप्रणयेन युक्ताः वेदान्तानि च वेदाश्च मन्त्रसम्रासमूर्तयः दशशब्दपुराणानि षट्शास्त्राणि तदायुयुः अंगात्य सदस्तत्र पुष्करादि सरांश च क्षेत्राणि च सदिश सर्व दण्डकादिवनानि च नहादयो यस्तत्र देवकन्द्रपदानवः गुरुत्वा तत्र नायादान् गुरुः सम्बोध्य वचाणयत् दीक्षितारथेनाद तत्तमासनमुत्तमं कुमारवन्तिता सर्वे निषेधो कृष्णतत्पराः वैष्णवाश्च विरक्ताश्च न्यासिनो ब्रह्मचारिणः मुखभागे स्थिताश्च तदक्रीर्णार्थस्थितः एकभागं ऋषिगणाश्च तदन्यत्र दिवोकसः वेदोपनिषदो अन्यत्र तीर्थान्यत्र स्त्रियो अन्यतः जयशब्द नमःशब्दः शङ्खशब्दस्तदैव च चूर्णराजप्रसूनानं निक्षेप्य सुमहानभूत् विमानानि समारुह्य कियन्तो देवनायकः अल्पवृक्षप्रसूनिस्तान् सर्वंस्तत्र समागिरन् सदुवाच एवं तेषु एकचित्तेषु श्रीमद्भागवतस्य च माहात्म्यं वोचते स्पष्टं नारदाय महात्मने कुमारौचुः आदिदेवन्यदे अस्माभिर्महिमा सुखशास्त्रजः यस्य श्रवणमात्रेण मुक्तिकरतले स्थिता सदा सेव्या श्रीमद्भागवती कथा यस्याः श्रवणमात्रेण हरिचित्तं समाश्रयेत् ग्रन्थाष्टादशसागर्षो द्वादशस्कन्धसंविदः परिशुद्धसुखसंवादः शृणु भागवतं च तत् तावत्संसारचक्रे अस्मिन् भ्रमदे अज्ञानतपुमान् यावत् कर्णकथा नास्ति सुखशास्त्रकथाक्षणं किं सदे बहिः शास्त्रैः पुराणैश्च ब्रह्मावहिः एकं भागवतं शास्त्रमुक्तिदानेन गच्छति कदा भागवतस्यापि नित्यं भवति यत्गृहे तद्गृहं तीर्थरूपं हि वसतां पापनाशनम् अश्वमेधसहस्राणि वाजपेयशतानि च सुखशास्त्रकथायाश्च कलां नार्हन्ति षोडशीं तावत् पापानि देहेऽस्मिन् निवसन्ति तपोधनः यावन्न श्रूयते सम्यक् श्रीमद्भागवतं नरैः न गङ्गाया न गया काशीपुष्करं न प्रयागं सुखशास्त्रकथायाश्च फलेन समदां नयते श्लोकार्थं श्लोकपादं वा नित्यं भागवतत्वं पठस्व स्वमुखेनैव यदिच्छसि परां गतिं वेदादिवेदमादाच्च पौरुषं सूक्तमेव च तयि भागवतं चैव द्वादशाक्षर एव च द्वादशात्मप्रयागश्च कालं संवत्सरात्मकः ब्राह्मणश्चाग्निहोत्रं च सुरभिर्द्वादशी तथा तुलसीच्च वसन्तश्च पुरुषोत्तमे एव च ये देशं तत्पदप्रज्ञे न पृथग्भावयिष्यते यश्च भागवतं शास्त्रं वाचयेत् तत्ततो निशम जन्मकोटिकृतं पापं नश्यते नात्र संशयः श्लोकार्थं श्लोकपादं वा पठेत् भागवतं च यः नित्यं पुण्यम् अवाप्नोति राजसु याश्वमेधयोः वक्तं भागवतं नित्यं कृतं च हरिचिन्तनं तुलसीपोषणं चैव धेनूनां सेवनं समम् अन्तकाले तु येनैव श्रूयते सुखशास्त्रवाक् प्रीत्या तस्यैव वैकुण्ठं गोविन्दपि प्रयच्छति हेमसिंहगिदं चैदत्त वैष्णवाय तदादि च कृष्णेन सखसायुज्यं सा पुमान् लभते ध्रुवम् आजन्ममात्रमभियेन षडेन किञ्चित् चित्तं विदाय सुखशास्त्रकथानपीता चाण्डालवश्च खरवत्पदतेन नीतं मिथ्या स्वजन्म जननी जनिदुःखपाच जीवश्चव निगृतः सदुपापकर्म येन श्रुतं सुखकथावचनं न किञ्चित् दिक्तं नरं पशुसमं भुवि पारुरूपम् एवं वदन्ति दिविदेव समाजमुख्याः दुर्लभैव कदा लोके श्रीमद्भागवतोद्भवा कोटिजन्म समुत्तेन पुण्येनैव लप्यते तेन योगनिधे श्रीमन् श्रोतव्यास प्रयत्नतः तेनानां नियमो नास्ति सर्वदा श्रवणं मदम् सत्येन ब्रह्मचर्येण सर्वदा श्रवणं मदम् असख्यत्वात् खलु प्राबोध्यो विशेषो अर्थसुखाक्षया मनोवृत्तिजयश्चैव नियमाचरणं तदा दीक्षां कर्तुम् असख्यत्वात् शब्दः श्रवणं मदम् सत्तादश्रवणे नित्यं मागे तावत्ति यत्फलं तत्फलं सुखदेवेन शब्दः श्रवणे कृतं मनसश्च आजयात् रोगात् पुंसां चैवायुषयात् कलेदोषबहुत्वाश्च शब्दः श्रवणं शब्दः श्रवणं मदम्
यत्परं नास्ति तपसा न योगेन समाधिना अनायासेन तत्सर्वं शब्दाः श्रवणे लभेत् यज्ञात् शब्दाः श्रवणे लभेत् यज्ञात् गच्छति शब्दाः गच्छति व्रतात् तपसो गच्छति प्रोच्चैः तीर्थात् नित्यं हि गच्छति योगात् गच्छति शब्दाः ध्यानात् ज्ञानाश्च गच्छति किं ब्रह्मो गर्जनं तस्य किं ब्रह्मो गर्जनं तस्य रे गच्छति षडुवाच सा आश्चर्यं एतत् कथितं कथानकं ज्ञानादिधर्मान् विखनय्य साम्प्रतं निश्चयसे भागवतं पुराणं जातं कुतो योगविदादिसूचकम् सुतवाच यदा कृष्णो तरां त्यक्त्वा स्वपदं गन्तुमुद्यतः एकादशं परिश्रुत्याप्युत्तवो वाक्यमपरवेत् उतवाच त्वं तु यास्यसि गोविन्द भक्तखाद्यं विधाय च मच्चित्ते महति चिन्तां त्वां श्रुत्वा सुगमावह आगुदायं खलिर्घोरो भविष्यन्ति पुनः खलाः तत्सङ्गेनैव सन्ताभिः गमिष्यन्ति उक्तदां तदा बालवदी भूमिर्गोरुभेयं कमाश्रयेत् अन्यो न दृश्यते राधा त्वत्कमललोचन अधसत्सु तयं कृत्वा भक्तवत्सलमाव्रज भक्तार्थं सगुणो जातु निराघारोऽपि चिन्मयः तत्त्वयोगेन ते भक्ता कथं स्थास्यन्ति भूतले निर्गुणोपासने कष्टमद किञ्चित् विचार्ये इत्युक्तौ वच श्रुत्वा तत्प्रपासे अचिन्तयत् हरिः भक्ताबलं वराताय किं विधेयमयेति च स्वकीयं यद्भवेत्तेजस्तच्च भागवते अददात् तिरोधाय प्रविष्टोऽयं श्रीमद्भागवतार्णवं तेनैयं वाङ्मयं वृत्तिः प्रत्यक्षा वर्तते हरिः सेवनात् श्रवणात् पाठात् दर्शनात् पापनाशिनी शब्दः श्रवणं तेन सर्वेभ्याप्यधिकं कृतं साधनानि तिरस्कृत्य खलु धर्मो अयं विदितः दुःखदारिद्र्य दौर्भाग्य पाप प्रक्षालनाय च कामक्रोध जयार्थं हि खलु धर्म अयमिदः दुःखदारिद्र्य दौर्भाग्य पाप प्रक्षालनाय च कामक्रोध जयार्थं हि खलु धर्म अयमिदः अन्यदा वैष्णवी माया देवैरपि सुदश्च च कथं त्याजा भवेद्भुम्भिः शब्दाः अदप्रकीर्तितः सुदवाच एव नः श्रवणोरतन्मे प्रकाश्यमाणे ऋषिभिः सभायाम् आश्चर्यम् एकं समभूत् तदानीं तदुच्यते संशोधनशौनकत्वं भक्तिसुदौ तरुणौ गृहीत्वा प्रेमिकरूपा सकसा अभिरासित् श्रीकृष्ण गोविन्द हरे मुरारे नातेति नामानि मुहुर्वदन्ति तां चाकतां भागवतात्तभूषां सुचारवेषं तत्सु सदस्यः श्रीकृष्ण गोविन्द हरे मुरारे नातेति नामानि मुहुर्वदन्ति तां चाकतां भागवतात्तभूषां सुचारवेषं तदृशुः सदस्यः कथं प्रविष्टा कथमागतेयं मत्यमुनिनां इति तत्क्रियन्तः ओचु कुमार वचनं तदानीं कदा तदौ निष्पदितादुनेयम् एव किरसा ससुता निशम्य शरत्कुमार निजगाद नम्रा भक्तिर्वाच भवद्भिरत्यैव कथास्मि पृष्टा कलिप्रणष्टापि कथारसेन वाहं ददिष्टां यदना ब्रुवन्तु ब्राह्मा इदं तां गिरमुचिरेते भक्तेषु गोविन्द स्वरूपकर्त्री प्रेमगदत्री भवरोगहन्त्री सात्वं च दिष्टस्व सुधैर्य संशया निरन्तरं वैष्णवमानसानि तदोभिदोषः कलिजा इमित्वं द्रष्टुं न सक्ता प्रभुवाभिः लोके एवं तथाज्ञावसरे अभिभक्तिः तदा निषण्ण हरिदासचित्ते सकलभुवनमध्ये निर्धनास्ते अभिधन्य निवसति हृदि येषां श्रीहरेर्भक्तिर्येका हरिरभिनिजलोकं सर्वदा दो विहाय प्रविशति हृदि तेषां भक्तिसूत्रोपणतः भ्रूमत्यते किम् अधिकम् अहमानम् एवं ब्रह्मात्मकस्य भुवि भागवतापि तस्य यत्संशया निगदिते लभते सुभक्ता शोधापि कृष्णं समदामलमन्यधर्महि इति श्रीपद्मपुराणे उत्तरकाण्डे श्रीमद्भागवतमाहात्म्ये भक्तिकष्टनिवर्तनं नाम तृतीयोऽध्यायः। श्रीहरे नमः श्री नमः गोपिका जीवनस्मरण गोविंद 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 गोविंद। अद चतुर्थोऽध्यायः। सुदवाच अद वैष्णवक्षेत्रेषु दृष्ट्वा भक्तिमलौकिकीं यजलोके परित्यज्य भगवान् भक्तवत्सलः वनमालिकनश्यामः पीतवासमनोहरः काञ्चीकलापरुचिरलसन्मुकुटकुण्डलः त्रिभङ्गलहृदश्चारुकौस्तुभेन विराजितः कोडिमन्मथलावण्य हरिचन्दनचर्चितः परमानन्दचिन्मूर्तिः चिन्मूर्तिः मधुरो मुरलीधरः
आविवेश स्वभक्तानां हृदयान् अमलानि च वैकुण्ठवासिनो ये च वैष्णवापुत्रपादयः तत्कथाश्रवणार्थं ते गूढरूपेण संस्थिताः अदा जय जय राव रसपुष्टिरलौकिकी चूर्णप्रसन्नवृष्टिश्च मुहुः अप्यभूत् तत्सभा संस्थितानां च देहके आत्मविस्मृतिः पृष्ठश्च तन्मयावस्थां नारदवाक्यमब्रवीत् अलौकिक इयं महिमा मुनीश्वरः शब्दः जन्य अत्यविलोकितान्वय मूढाशरा ये पशुपक्षिणो अत्र सर्वे अपि निष्पापदमा भवन्ति अदन्तुलोके ननु नास्ति किञ्चित् चित्तस्य शोधय खलु पवित्रम् अहोपवित्रं सकरं तदैव कदा समानं नास्ति नौचान्यत् के विशुध्यन्ति वदन्तमह्यं शब्दः यज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशित कोऽपि नवीनमार्गः अमरावचः ये मानवा पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गगाः क्रोधाग्निदग्धा कुटिलाष्टकामिनः शब्दाः यज्ञेन खलु पुनन्ति ते सत्येन हीना पितृमातृदूषका तृष्णा सत्येन हीना पितृमातृदूषकाः तृष्णाकुलाश्चाश्रमधर्मवर्जितः ये ताम्बिका मत्सरिणो विहिंसकाः शब्दाः यज्ञेन खलु पुनन्ति ते पंचोक्रभावा चलचत्मकारिणः क्रूरा पिशाचा इव निर्दयाश्च ये ब्रह्मस्वपुष्टा व्यभिचारकारिणः शब्दाः यज्ञेन खलु पुनन्ति ते कायेन वाचा मनसा विपादकं नित्यं प्रकुर्वन्ति षडा हड्डेन ये परस्वपुष्टा मलिनादुराशयः शब्दाः यज्ञेन खलु पुनन्ति ते अत्र ते कीर्तयिष्यामि इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानि प्रजायते तुङ्गभद्रतटे पूर्वम् अभूत्पत्तनमुत्तमं यत्र वर्णः स्वधर्मेण सत्यसत्कर्म तत्पराः आत्मदेव पुरे तस्मिन् सर्ववेदविशारदः सौदस्मात्यश्च निष्णातो द्वितीयः भास्करः भिक्षुः विद्वां लोके तत्प्रिया तुन्दरी स्मृता स्ववाक्यस्थापिका नित्यं सुन्दरी सुकुलोद्भवा लोकवार्तरदा क्रूरा प्रायशो बहुजल्पिका स्वराज्य गृहगत्येषु कृपणा कलहप्रिया एवं निवसतो प्रेम्णा तम्बत्य रममाणयोः अर्थकामस्तयोरासन्न सुखाय गृहाधिगमं पश्चाद्धर्मां समारब्धा स्थाप्यं सन्तानहेतवे गोभु हिरण्यवासंसि तेनेप्च यश्च तत्सदा धनार्थं धर्ममार्गेण दाप्यं नीतं तदापि च न पुत्रना विवा पुत्री ततश्चिन्तातुरो पुरुषम् एकदा सत्युजो दुःखात् गृहे त्यक्त्वा वनं गतः मध्याह्ने दूषितो जातस्तडाकं समुपेयवान् वेत्वा जलं निषन्नस्तु प्रजादुःखेन कर्षितः मुहूर्ता तवे तत्रैव सन्न्यासी कश्चिदागतः अश्वापेतजलं तं तु विप्रहो यादस्तदन्तिकम् अत्वा च पादयोस्तस्य निष्पसन्न संस्थितपुरः यदिर्वाच कथं रोदिषि विप्रत्वं खाते चिन्ता पलीयसि वदत्वं सत्परं मह्यं स्वस्य दुःखस्य कारणं ब्राह्मणवाच किं ब्रवीमि रसे दुःखं पूर्वभावेन सञ्चितं मदीयः पूर्वजास्तोऽयं अवोष्णम् उपयुञ्चते मद्दत्तं नैव गृह्णन्ति प्रीत्यादेवात् जातयः प्रजादुःखेन शून्यहं प्राणं त्यक्तुम् इहागतः दिग्जीवितं प्रजाहीनं दिग्गृहं च प्रजां विना दिग्धनं चाणपत्यस्य दिक्कुलं सन्ततिं विना पाल्यते यया मया देनः सा वन्ध्या सर्वदा भवेत् या मया रोपितो वृक्षः सोऽपि वन्ध्यत्वम् आश्रयेत् यत्फलं मद्गृहायादं तस्य शीघ्रं विनश्यति निर्वाक्यस्य आणपत्यस्य किमदो जीवितेन मे यत्तत्त्व सर्वदोच्छिः तत्पार्श्वं दुःखपीडितः अदा तस्य यदचित्ते करुणाबुद्धिकरीयसि तद्बालाक्षरमाणं च वासयामास यो भवान् सर्वं ज्ञात्वा यदि पश्चात् विप्रमोचे सविस्तरम् यदिर्वाच मुञ्चज्ञानं प्रजारूपं बलिष्ठा कर्मणा गतिः विवेकं तु समासात्य त्यज संसारवासनां शृणु विप्रमयाद्यात्य प्रारब्धं तु विलोकितं शब्दजन्मावधि तव पुत्रो नैव च सन्दते सगरो दुःखम् अपापाङ्गपुराक तदा रे मुञ्जात्य कुटुम्बाशां सन्यासे सर्वदा सुगम् ब्राह्मणवाच विवेकेन वपेत् किं मे पुत्रं देहि बलादपि नो चेत् त्यजाम्यहं प्राणंस्तदग्रे शोकमूर्छितः पुत्रादिसुखहीन अयं सन्न्यासशुष्कैभिः गृहस्थसरसो लोके पुत्रपौत्रसमन्वितः इति विप्राग्रहं दृष्ट्वा प्राप्रवित्स दबोधनः चित्रकेतुर्गदः कष्टमविधिलेख विमाचनात् न यास्यसे सुखं पुत्रात् यदा दैवहदोत्यमः अदो हडेन युक्त असिः ह्यर्तिनं किं वदाम्यहम् अस्याग्रहं
तस्य आक्रहं समालोक्य बलमेकं स दत्तवान् इदं वक्ष्ये पत्न्या त्वं ततः पुत्र भविष्यति सत्यं शौचं तया दानं एकभक्तं तु भोजनं वर्षावधि स्त्रिया कार्यं ध्यानपुत्रादिनिर्मलः एवमुक्त्वा ययो योगी विप्रस्तो गृहमागतः पत्न्या पाणौ फलं तत्त्वा स्वयं यादस्तो कुत्रचित् करणीकुटिलादस्य सख्यगृहे च रुदतः अहो चिन्ता ममोत्पन्नः फलं चाहं न भक्षये फलपक्षेण गर्भस्यात् गर्भेण उदरवर्तिता स्वल्पपक्षं तदा आसक्तिर्गृहकार्यं कथं भवेत् दैवात् गाढे बृहत् ग्रामे फलायद् गर्भिणी कथं सुखवन्ने निवसत् गर्भस्थं वृक्षे कथम् उत्सृजेत् दीर्घक्षेदागतो गर्भस्तथा मे मरणं भवेत् प्रसूतोदाहरणं दुःखं सुकुमारी कथं सखे मन्ताय मयि सर्वस्वं ननान्ता संहरे तदा सत्यशौचादि नियमो दुरारात्य स दृश्यते कारणे फारणे दुःखं स्वसुतायाश्च वर्तते वन्त्या वा विदर्भा नरहि सुखे निश्चयति मे मतिः एवं कुतर्कयोगेन तत्फलं नैव पक्षितं प्रत्यापृष्टं फलं भुक्तं चेति तयेरिदम् एकदा भगिनी तस्यास्तत्गृहं स्वेच्छया आगता तदक्रियकरितं सर्वं चिन्तयेयं महतिं हि मे दुर्बलादेन दुःखेन षड्जे हरवाणि किं सा प्रवीण मम गर्भो अस्ति तं दास्यामि प्रसोदितः तावत्कालं सकर्वेभः गुप्ता दृष्टगृहे सुखं वित्तं मत्प्रदेशश्च सदे दास्यति बालकं षाण्मासिको मृतो बालः इदलोको वदिष्यति तं बालं पोषयिष्यामि नित्यमाहत्य ते गृहे फलमर्पय तेन वित्तं परीक्षात्वं तु साम्प्रतं तत्तदाचरितं सर्वं तदैव स्थिरस्वभावतः आदकालेन सा नारिः प्रसूता बालकं तथा आनीय जनको बालं रहस्य तुन्तुलिं तदौ तया च गदितं वत्रेः प्रसूत सुखमर्पकः लोकस्य सुखमुत्पन्नम् आत्मदेव प्रचोदयात् अदो दानं तुजादित्यो जातकर्म विधाय च ईदवादित्रकोशावत् तद्वारे मङ्गलं बहु पत्रप्रविद्वाक्यं स्तन्यं नास्ति कुचे मम अन्यस्तन्येन निर्दुक्तः कथं पुष्णामि बालकं मत्वसश्च प्रसूताया स्मृतो बालस्तु वर्तते तामाखाद्य गृहे रक्षा साधे अल्पं वशिष्यति पदिना तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य तन्तुखारिति नाम मात्रा प्रतिष्ठितं त्रिमासे निर्गते छाद साधेन सुषुभे अर्भकं सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं दृष्ट्वा प्रसन्न विप्रस्तु संस्कारेण स्वयमाददे मत्वाश्चर्यं जना सर्वे तितृक्षात्वं समागतः वाक्योदयो अदनः जात सत् आत्मदेवस्य पश्यत तेन्वा बालप्रसोदस्तु देवरूपेति कौतुकं न ज्ञातं तत्र कस्यन्तु केनापि पिधियोगतः गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम चाहुरत् कियत्कालेन तौ जातः तरुणौ तनया बुभौ गोकर्णपण्डितो ज्ञानिः वृत्तुन्दुघारी महाकलः स्नानशौचक्रियाहीन दुर्भक्षिक्रोधवर्तितः दुष्परिग्रहकर्ता च शवहस्तेन भोजनं चौरसर्वजनद्वेषे परवेश्म प्रदीपकः कारणायर्पकान् तत्त्वा सत्यकोपेत्यपादयत् हिंसकशस्त्रधारिच्च दिनान्ताणां प्रवीडकः चाण्डालविरधो नित्यं पाशहस्तस्वसङ्गतः तेन वैश्याङ्गसङ्गेन पितृयं वित्तं तु नाशितम् एकदा पितरौ दाद्य पात्राणि स्वयम् आहरत् तत्पिता कृपणा प्रोच्चे धनहीनो रुदतः वन्द्यत्वं तु समीचीनं कुपुत्र दुःखदायकः क्व तिष्ठामि क्व गच्छामि क्व मे दुःखं व्यपोहयेत् प्राणं त्यजामि दुःखेन हा कष्टममे संस्थितं तदानीं तु समागत्य गोकर्णो ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन् असरखलसंसारदुःखरूपी विमोहकः सुतगास्त्यः धनं कस्य स्नेहवान् ज्वर्द्यानिशम् नचेन्द्रस्य सुखं किञ्चित् न सुगमचक्रवर्तिनः सुगमस्ति विरक्तस्य वणिर्यकान्तजीविनः मुञ्चज्ञानं प्रजारूपं मोहदो नरके गतिः निपदिष्यन्ति देहोऽयं सर्वं त्यक्त्वा वनं व्रज तत्वाक्यं तु समाकर्ण्य कन्तुकामपिता प्रवृत्ति किं कर्तव्यं वने ताद तत्त्वं वद स विस्तरं हन्तगोपे स्नेहपाशपत्तपङ्कुरहं षडः कर्मणा वदितो नूनं मामोत्तरौ दयानिधे गोकर्णोवाच देहे अस्ति मांसरुधिरे अभिमदित्य च त्वं देहे अस्ति मांसरुधिरे अभिमदित्य च त्वं जायासुधादिषु सदा ममतां विमुञ्च जायासुधादिषु सदा ममतां विमुञ्च
पश्यानिशं चकदितं क्षणभङ्गनिष्ठं वैराग्यरागरसिको पपभक्तिनिष्ठः धर्मं भजस्व सरदं त्यजलोकधर्मान् सेवस्व साधुपुरुषं जहि कामदृष्टाम् अन्यस्य दोषगुणचिन्तनम् आशु मुक्त्वा सेवा कदा रसम् अहो नितरां प्रभुत्वं सेवा कदा रसम् अहो नितरां पिबत्वं ये एवं सदोक्ति वसतो अविग्रहं विहाय यादो वनं स्थिरमतिर्गतषष्टिवर्षः यक्तो हरिरनुदिनं परिचर्य यासं श्रीकृष्णमापनेदं दशमस्य पाठात् इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये विप्रमोक्षो नाम चतुर्थोऽध्यायः। श्री हरिनमः शरणमः गोपिकाजीवनस्मरणं गोविन्द गोविन्द। अद पंचमो अध्यायः। सुदवाच पितर्युपरदेन जननीताडिता प्रशम क्ववित्तं तिष्ठति प्रोहि हानिष्यलत्तया न चेत् इति तद्वाक्य सन्द्रासान् जनन्यात् पुत्रदुःखतः कोपे पादकृतो प्रातो तेन सह नितनं गता वकर्णस्थित्र यात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरः नापि पान्तवः स्तुन्दुकारि गृहादिष्टत्व पञ्चपन्या वधुव्रतः आद्यकृकर्मकर्ता च तत्पोषण विमूढदिः एकदा कुलडास्तास्तो भूषणान्याभिलप्सवः तदत्तं निर्गतो गेहात् कामान्तो वृत्तिमस्मरन् यदसदस्य संहृत्य वित्तं रेष्म पुनर्वगतः ताप्य अयच्छत् सुवस्त्राणि भूषणानि हीयन्ति च बहुवित्तचयं दृष्ट्वा रात्रौ राजो व्यचारयन् शौर्यं करोत्यसवो नित्यमदो राजा गृहीष्यति वित्तं हृत्वा पुनश्चैनं मारयिष्यति निश्चितम् अदो अर्थगुप्तये गूढम् अस्माभिः किं न हन्यते निहत्यैनं गृहीत् पार्थं यास्यामि यत्र कुत्रचित् इति निश्चयं कृत्वा सप्तं सम्पत्य रश्मिभिः पाशं खण्डे निधाय तन्मृत्युमुपचक्रमुः त्वरितं न ममारासो चिन्तायुक्तस्तथा भवन् तप्ताङ्गारसमूहांश्च तन्मुखैः विशिक्षुभुः अग्निज्वालादिदुःखेन व्याहुलो निधनं गतः तं देहमुमुचुर्गते प्रायसाहसिका स्त्रियः न ज्ञातं तत्सकस्यन्तु केनापि तं तथैव च लोके पृष्टा वदन्ति स्म दूरं यादत् प्रियो हिनः आगमिष्यति वर्षास्मिन् विकर्षितः स्त्रीणां नैव तु विश्वासं दुष्टानं कारयद्बुधः विश्वासय्य स्थितो मूढः स दुःखैः परिभूयते सुधामयं वचो यासां कामिनं रसवर्तनं हृदयं सुरताराभं प्रियको नाम जोषितां संहृत्य वित्तं ता यादः कुलडा बहुपत्रकाः द्वन्द्वकारी फपोवाद महान् प्रेत कुकर्मतः वात्युरुपतरो नित्यं तावन्दशदिशो अन्तरं सीतादप परिकृष्टो निराहार पिपासितः न लेपे शरणं क्वाभिः हा दैवेदि मुहुर्वदन् कियत्कालेन को कर्णो मृदं लोहात् तबुध्यते अनादं तं विदित्वैव कयाशात्तम् अशीकरत् यस्मिन् स्थिते तु संजातिः तत्र शात्तम् अवर्तयत् एवं भ्रमन् सकोकर्णः स्वपुरं संभवेयवान् रात्रौ गृहाङ्गणे स्वप्नम् आगतो आरक्षितपरैः तत्र स्वप्नं न विज्ञायः तुन्दुकारि स्म पान्तवं निषेधे दर्शयामासः महारौत्रतरं बभुः सकर्मेष सकृतस्ति सकृश्च महिषो अपवत् सकृतिन्द्रः सकृच्चाग्निः पुनश्च पुरुषो अपवत् वैपरीत्यमिदं दृष्टः क्व कर्णः दैत्यसंयुतः अयं दुर्गतिः क्वाभिः निश्चित्याद तमप्रवृत् क्व कर्णवाच हस्तमुक्रतरो रात्रौ खुदो वा यादो दशामि मां किं वा प्रेतपिशाच वा राक्षसो असिधि संसनः संसनः सुदवाच एवं पृष्ठ सदा तेनः रुरोदच्छहि पुनः आसक्तः वचनोच्चारः संख्यामात्रं चकारः तदाञ्चलव जनं कृत्वा गोकर्णस्तम् उदैरयत् तत्सेकः हतपापो असव प्रवक्तमुपचक्रमे प्रेतवाच
अहम राधा तदीय अस्मि तुन्दुखारिति नामतः स्वकीयेनैव दोषेणः ब्रह्मत्वनाशितं मया कर्मणा नास्ति संख्या मे महाज्ञाने विवर्तिनः लोकानां हिंसकस्वाहं स्त्रीभिर्दुःखेन मारितः अदप्रेतत्वमावन्नः दुर्दशं च महां जहम् वादाहारेण जीवामि हि दैवादेन बलोदयात् अहो बन्धु कृपा सिन्धु मामाशु मोचय को कर्णवचनं सत्त्वा तस्मै वाक्यमदाप्रवृत्ते को कर्णवच तदत्तं तु कयापिण्डो मया दत्तविधानद तत्कथं नैव मुक्तासि मम आश्चर्यम् इदं महत् कया शातं न मुक्तिश्चेत् उद्वायो न वरस्त्विह किं विधेय मया प्रेततत्त्वं वद सविस्तरं प्रेतवाच मया शतेनापि मुक्तिर्मे न भविष्यति उपायम् अवरं किञ्चित्त्वं विचार्य साम्प्रतम् एतद्वाक्यमाहन्य गोकर्णो विस्मयं गतः सदसत्तेन मुक्तिश्चेत् असाध्यं मोचनं तव इदानीं तु निजं स्थानम् आदिष्ट प्रेतनिर्भयः तन्मुक्तिसाधकं किञ्चित् आचरिष्ये विचार्य च सदसत्तेन मुक्तिश्चेत् असाध्यं मोचनं तव इदानीं तु निजं स्थानम् आदिष्ट प्रेतनिर्भयः तन्मुक्तिसाधकं किञ्चित् आचरिष्ये विचार्य च तन्मुक्तिसाधकं किञ्चित् आचरिष्ये विचार्य च तुन्दुखारि निजस्थानं देनादिष्टस्ततो गतः गोकर्णश्चिन्तयामास तां रात्रिं न ततत्यगात् प्रातस्तमा कथं दुष्टः लोकः प्रीत्या समागतः तत्सर्वं कथितं तेन यच्चादं च यदा निशि विद्वांस योगनिष्ठाश्च ज्ञानिनः ब्रह्मवादिनः तन्मुक्तिं नैव ते अवश्यन् पश्यन्ति शास्त्रसंशयान् ततः सर्वैः सूर्यवाक्यं तन्मुक्तस्थापितं परं गोकर्णस्तम्भनं चक्रे सूर्यवेकस्य वै तदा तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकं तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकं तच्छ्रुत्वा दूरतसूर्ये सुस्फुटमित्यप्यभाषत श्रीमद्भागवतान्मुक्तिः शब्दाहं वाचनं गुरु श्रीमद्भागवतान्मुक्तिः शब्दाहं वाचनं गुरु इति सूर्यवच सर्वैर्धर्मरूपं तु विश्रुतम् सर्वप्रवणं प्रयत्नेन कर्तव्यं सुगुरं तिदं गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः तत्र संश्रवणार्थाय देशग्रामजनाययुः पङ्क्वन्तवृत्तवन्तश्च देवैः पापक्षयाय वै समाजस्तु महाञ्जातः देवविस्मयं कारकः यदि वासनम् आस्तायः गोकर्णः अकथयत् कदां स प्रेताभिः तदा रायतः स्थानं पश्यन् यतस्ततः शब्दग्रन्थियुतं तत्र पश्यत् कीचकमुच्छ्रितं तन्मूलचित्रमाविश्यः श्रवणार्थं स्थितो ह्यसौ मातुरूपी स्थितिं कर्तुम् अशक्तो वंशमाविशत् वैष्णवं ब्राह्मणं मुख्यं स्वतारं परिकल्प्य सः प्रथमस्कन्धतः स्पष्टम् आख्यानं तेन च अकरोत् दिनान्ते रक्षिता गादा तदा चित्रं बभूवः हंसैकग्रन्थिभेदो अभूत् सप्तम प्रस्युतां सदां तृतीय अग्नि तदा सायं तृतीयग्रन्थिवेदनं तृतीय अग्नि तदा सायं तृतीयग्रन्थिवेदनम् एवं सप्तदिनश्चैव सप्तग्रन्थिविभेदनं कृत्वा सत्पादशस्कन्धश्रवणात् प्रेरतां जहुः दिव्यरूपधरो जातस्तुलसीदाम मण्डितः पीतवासगणश्यामो मुहुडीकुण्डलान्वितः प्रणामप्रादरं सत्यो गोकर्णमिति चाप्रवेत् त्वयाहं पोषितः बन्धुः कृपयः प्रेतकस्मलात् तन्या भागवती वार्ता प्रेतपीडाविनाशिनी शब्दभिः तदा जन्यः कृष्णलोकफलप्रदः कम्पन्ते सर्वभवानि शब्दः श्रवणे स्थिते अस्माकं प्रणयं सत्यः कदा चेयं करिष्यति आत्र शुष्कं लघुस्थूलं वाङ्मनः कर्मभिः श्रवणं विधिखत् पापं पापकः समितो यतः अस्मिन् वैः भारते वर्षे सूर्यभिर्देव संसदि अखदाश्राविणां स्पंसां निष्फलं जन्म कीर्तितं किं मोहदः रक्षितेन सुपुष्टेन बलियसा अत्रिवेण शरीरेण सुखशास्त्रं कदां विना अस्ति स्तम्भं स्नायुपत्तं मांसशोणितलेपितं सर्वाभरणत्वं दुर्गन्धं पात्रं मूत्रपरिशुः जराशोकविभागार्थं लोकमन्दिरमातरं दुष्पूरं दुत्तरं दुष्टं सदोषं क्षणभङ्कुरं रविविट्टभस्मसंख्यान्तं शरीरमिति वर्णितम् अस्थिरेण स्तरं कर्म कुतोऽयं साधयन्नहि यत्पादसंस्कृतं चान्नं सायं तश्च विनश्यति तदीयरससम्पुष्टे खायखा नाम नित्यता शब्दः श्रवणात् लोके प्राप्यते निकटे हरिः निकटे हरिः निकटे हरिः अदुदोषनिवृत्त्यर्थं अदुदोषनिवृत्त्यर्थं वेददेवैः साधनं
वत्पतायैव द्वयेषु नमशकायैव चन्द्रषु जायन्ते मरणायैव कदा श्रवणवर्जितः षडस्य शुष्कवंशस्य यत्र ग्रन्थि विभेदनं क्षेत्रं किमु तथा चित्तग्रन्थिभेद कदा श्रवात् विद्यते हृदयग्रन्थे चित्यन्ते सर्वसंशयः श्रीयन्ते चासि कर्माणि शब्दः श्रवणे कृते संसारकर्तमालेव प्रक्षालनपडीयसि कदा स्थिते चित्ते मुक्तिरेव बुधे स्मृताः एवं प्रभृति वै तस्मिन् विमानमाहमत् तदा वैकुण्ठवासिपयुक्तं प्रस्फुरत्युक्तिमण्डलम् सर्वेषां सस्यदं वेजः विमानं तं दलिस्वतः विमाने वैष्णवान् वीक्ष्य गोकर्णवाक्यमब्रवीत् गोकर्णवाच अत्र बहवः सन्ति श्रोतारः मम निर्मलः आनिदानि विमानानि न तेषां युगपत्कुतः श्रवणं समभागेन सर्वेषाम् इह दृश्यते फलभेदः कृतो जातः ब्रुवन्तु हरिप्रियः हरिदासौचुः श्रवणस्य विभेदेन बलभेद अत्र संस्थितः श्रवणं तु कृतं सर्वेण तथा मननं कृतं बलभेदस्ततो जातः भजनादपि स्मरणत् शब्दरात्रमुपेक्ष्यैव प्रेतेन श्रवणं कृतं मननादि तथा तेन स्तरचित्ते कृतं पुरुषम् आतृडं च हतं ज्ञानं प्रमादेन हतं श्रुतं सन्दिग्ध हि हदो मन्त्रो व्यक्रचित्तो हदो जपः अवैष्णवो हदो देशः हदम् अशास्त्रं हदं शास्त्रम् अपात्रकं हदमश्रोत्रिय ज्ञानम् अनाचारं हदं कुलं विश्वासो गुरुवाक्येषु स्वस्मिन् दीनत्वभावना मनोदोष च यश्चैव कथायां निश्चला मतिः एवमादिकृतं च स्यात् तदा वै श्रवणे फलं पुनः श्रवन्ते सर्वेषां वैकुण्ठे वसति ध्रुवं क्व कर्णदव गोविन्दो क्व लघं दास्यति स्वयम् एवमुक्त्वा ययो सर्वे वैकुण्ठं हरिकीर्तनाः श्रावणे मासिको कर्ण कदामोचे तथा पुनः सप्तरात्रपदिं भोजः श्रवणं तैः कृतं पुनः कदा समाप्तो यज्जातमं स्वगतं तश्च नारद विमाने सखभक्तश्च हरिराविर्बभूवः जय शब्द नमः शब्दस्तत्रासन् बहवस्तदा पाञ्चजन्यत्वनिं चक्रे हर्षात् तत्र स्वयं हरिः कोकर्णं तु समालिङ्ग्य अकरोत् सदृशं हरिः श्रोत्रनन्यान् कणस्यामान् पीतकौशेयवाससः किरीटिनः कुण्डलिनस्तदा चक्रे हरिक्षणात् सक्रामीये स्थिता जीवः अश्वचण्डालजातयः विमाने स्थापितास्ते अभिः गोकर्णकृपया तथा प्रेषितः हरिलोके ते यत्र गच्छन्ति योगिनः गोकर्णेन स गोपालः गोलोकं गोपवल्लभं कदा श्रवणतः प्रीतः नित्ययो भक्तवत्सलः अयोध्यवासिनः पूर्वं यदा रामेण संगतः तदा कृष्णेन ते नीता गोलोकं योगिदुर्लभं यत्र सजस सोमस्य चित्राणं न गति कदः तं लोकं हि कदास्ते तु श्रीमद्भागवताश्रवात् भ्रूमात्रते किं बलवन्तमुज्ज्वलं शब्दः यज्ञेन कदा सुसञ्चितं कारणे गोकर्ण कदा अक्षरो यैः पीदस्यते गर्भकदा न भूयः वाताम्बपर्णाशन देहशोषणैः तवभिरुक्रैश्चरकालसञ्चितैः योगस्य संयान्ति नदां गतिं वै शब्दः कादा श्रवणेन यान्ति याम् इति कासमिमं पुण्यं शाण्डिल्य अपि मुनीश्वरः पठदे चित्रकूटस्थो ब्रह्मानन्दपरिप्रदः आख्यानं यदत् परमं पवित्रं शुद्धं सकृत्वै विदहेत् अगौगम शान्ते प्रयुक्तं पितृतृप्तिमावहेत् नित्यं सुबाडात् अबुनर्भवं च इति श्रीपद्मपुराणे उत्तरकाण्डे श्रीमद्भागवतमाहात्म्ये गोकर्ण मोक्षवर्णनं नाम पंचमोऽध्यायः। श्रीहरिनमः शरणमः गोपिकाजीवनस्मरण गोविन्द गोविन्द। श्रीहरिनमः गोपिकाजीवनस्मरण गोविन्द गोविन्द। अथ षष्ठाध्यायः। कुमारवचुः आदित्य सम्प्रवक्ष्यामः शब्दः श्रवणे विधिं सहायर्वसविश्चैव प्रायः सात्या विधिस्मृतः दैविक्यं तु समाहूय मुहूर्तं प्रत्ययत्नतः विवाह यादृशं वित्तं तादृशं परिकल्पयेत् नवस्य आश्विनर्जौ च मार्गशीर्ष सुचिर्नवः एते मासा कदारम्भे स्वतृणं मोक्षसूचकाः मासानां विप्रहेयानि हितानि त्याज्यानि सर्वतः सहायश्चेदरेः ततः कर्तव्यः स्वोद्यमाश्चये देशे देशे तदा सेयं वार्ता प्रेष्य प्रयत्नतः भविष्यति कदा छात्र हन्तव्यं कुटुम्बिभिः दूरे हरिकथा केचित् दूरे चाच्युतकीर्तनः स्त्रियसूत्रात् योग्य च तेषां बोधो यदो भवेत् देशे देशे विरक्ता ये वैष्णवः कीर्तनोत्सुकः देशव्यवत्रं प्रेष्यं च तद्लेखनमिति इदं सदां समाजो भविदः सप्तरात्रं सुदुर्लभः अपूर्वरसरूपैव कदा छात्र भविष्यति श्रीबाहोदपीयूषपाणाय रसलम्बडः भवन्तः तदा अशिक्रमायाद प्रेमतत्परः नावकाश कदाचित् चेद्दिनमात्रं तदा विदु सर्वदागमनं कार्यं क्षणो अत्रैव सुदुर्लभः।
एवम् आहरणं तेषां कर्तव्यं वणिगेन च आहुन्तकानां सर्वेषां वासस्थानानि कल्पयेत् तेवापि वने वापि गृहे वा श्रवणं वदं विशालवसद यत्र कर्तव्यं तत्कथास्थलं स्वधनम् अर्चनं भूमिर्लेपनं तादमण्डलं गृहोपस्करगुमतृत्य गृहकोणे निवेशयत् अर्वाक् पञ्चाहतो यत्नात् आस्तीर्णानि प्रमेलयेत् कर्तव्यमण्डपः प्रोच्चैः कदलीखण्डमण्डितः फलपुष्पतलैर्वृक्ष्वक् विधानेन विराजितः चतुर्दक्षोपचारो वो बहुसम्पद्विराजितः उत्तम सदैवलोकस्य कल्पनिका सविस्तरं देशो विप्रविरक्तास्य स्थापनीया प्रवद्य च पूर्वं देशम् आसनानि कर्तव्यानि यदोत्तरं रक्तश्चापि तथा दिव्यमासनं परिकल्पयेत् उदङ्मुखो भवेत् वक्ता स्वदा वै प्राङ्मुखस्तदा प्राङ्मुखश्चेत् भवेत् वक्ता स्वदा स्वदङ्मुखस्तदा अथवा पूर्वदिक्त्ययः पूज्यभोजकमत्यतः श्रोत्राणाम् आगमे प्रोक्ता देशकालादिको विधिः विरक्त वैष्णव विप्रः वेदशास्त्रविशुद्धिकृत् दृष्टान्तकुशलो धीरोः वक्ता कार्यादिनिस्पृहः अनेकधर्मविभ्रान्ताः शयनः पाखण्डवादिनः सुखशास्त्रकथोच्चारे त्याज्यास्ते यदि पण्डितः वक्तुं पार्श्वे सहायार्थमन्यः स्थाप्यस्तदा पितः पण्डितः संशयच्चेत लोकबोधनतत्परः वक्त्रशौरं प्रकर्तव्यं दिनात्तर्वाक्प्रताप्तये अरुणोदये असौ निर्वत्यः शौचं स्नानं समाचरेत् नित्यं संक्षेपतः कृत्वा सन्ध्याद्यं स्वं प्रयत्नतः कदा विघ्नविघाताय गणनादं प्रबोधयेत् पितॄन् संस्थाप्य श्रुत्यर्थं प्रायश्चित्तं समाचरेत् मण्डलं च प्रकर्तव्यं तत्र स्थाप्य हरिस्तदा कृष्णमुद्देश्य मन्त्रिणः चरेत् पूजाविधिं क्रमात् प्रदक्षिणा नमस्कारान् भोजान्ति स्तुतिमाचरेत् संसारसागरे मग्नं दीनं मां करुणानिधे कर्ममोहगृहीताङ्गमामुत्तरभवार्णवात् श्रीमद्भागवतस्यापि तद पूजा प्रयत्नतः कर्तव्या वेदना प्रीत्या धूपदेव समन्विता तदुश्रीबलं तत्त्वा नमस्कारं समाचरेत् स्तुतिः प्रसन्नचित्तेन कर्तव्या केवलं तदा श्रीमद्भागवताख्योऽयं प्रत्यक्षकृष्ण एव हि स्वीकृतोऽसि मया नाद मुक्त्यर्थं भवसागरे मनोरथमधियोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव श्रीमद्भागवताख्योऽयं प्रत्यक्षकृष्ण एव हि स्वीकृतोऽसि मया नाद मुक्त्यर्थं भवसागरे मनोरथमधियोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव एवं तेन वच प्रोच्य व्यक्तारं चाद पूजयेत् सम्भुष्यवस्त्रभूषाभिः पूजन्तितं च संस्तवेत् सुखरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत् कदा प्रकाशेन मदज्ञानविनाशय सुखरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत् कदा प्रकाशेन मदज्ञानविनाशय तदक्रनियमः पश्चात् कर्तव्यश्रेयसे मुदः शब्दरात्रं यथाशक्त्या धारणीय स एव हि वर्णं पञ्चविप्राणं कदा भङ्गविनिवृत्तये कर्तव्यं तैर्हरेजाप्यं द्वादशाक्षरविद्यया ब्राह्मणान् वैष्णवांश्चान्यांश तदा कीर्तनकारिणः अथवा सम्बोधितज्ञ स्वयमासनमाविशेत् लोकवित्तधनाघार पुत्रचिन्तां युतस्य च कदाचित् सत्तमधिः स लभेत् फलमुत्तमम् आसूर्योदयम् आरोप्य सातत्रिप्रहरान्तकम् वाचनीया कदा सम्यक् धीरखण्डं सुधीमता कदा विरामः कर्तव्यो मध्याह्ने कडिकात्पयं तत्कदा मनु कार्यं वहि कीर्तने वैष्णवैस्तदा मलमूत्रजयार्थं हि लक्वाहार सुखावः हविष्यानेन कर्तव्यो ह्येकवारं कदातिना प्रवर्ष्य शब्दरात्रं वै शक्तिश्चेत् शृणुयात् तदा कृतबाणं पयप्राणं कृत्वा वै शृणुयात् सुगम फलाहारेण वा वाप्यं एकभुक्तेन वा पुनः सुखसाध्यं भवेत् कर्तव्यं श्रवणाय तत् भोजनं तु वरं मन्ये कदा श्रवणकारकं न भवासो वरप्रोक्तः कदा विघ्नकरो यदि शब्दः प्रतिदिनं पुंसं नियमान् शृणु नारद विष्णुदीक्षाविहीनानं नाधिकार कदा शवे ब्रह्मचर्य मतसुप्तिः पत्रावल्यां च भोजनं कदा समाप्तभुक्तिं च कुर्या नित्यं कदा वृद्धि तितलं मधुतैलं च करिष्ठानं तदेव च भावदुष्टं पर्यवेक्षितुं जह्या नित्यं कदा वृद्धि कामं क्रोधं मदं मानं मत्सरं लोभमेव च तम्बं मोहं तदा द्वेषं दौर्यश्च कदा वृद्धि वेदवैष्णव विप्राणं गुरुगो प्रतिदिनं तदा श्रीराजमहदां निन्तां वर्जयत्यः कदा वृद्धि अजस्वलान्त्यजं लेच पतितव्रात्यकैस्तदा त्यजवित्तवेदवाक्यश्च न वदेत्यः कदा प्रति सत्यं शौचं दयां मौनं
सत्यं शौचं दयां मौनम् आर्जवं व्यणयं तथा उदारमानसं तत्पदेवं कुर्यात् कदा प्रति दरिद्रस्य शय्ये रोगे निर्भाग्य पापकर्मवान् अणभत्यः मोक्षकामः शृणुयाश्च कदामिमाम् अपुष्पकाकवन्त्याश्च वन्त्याया च मृदार्भगा शवाद्गर्भा छया नारिः तया श्राव्य प्रयत्नतः एतेषु विधिना श्राव्य तदक्षयतरं भवेत् अत्युत्तमा कदा दिव्या कोडियज्ञफलप्रदा एवं कृत्वा व्रतविधिम् उद्यापनम् अदाचरेत् जन्माष्टमी व्रतमिव कर्तव्यं फलकाङ्क्षिभिः अहिंसनेषु भक्तेषु प्रायोन्नोत्यपणाग्रहः श्रवणेनैव बोधास्ते निष्कामः वैष्णवा यतः एवं नखाः यज्ञेऽस्मिन् समाप्ते श्रोतव्यस्तदा पुस्तकस्य च भक्तश्च भोजाकार्यादिभक्तितः प्रसादतुलसीमाला श्रोतृभ्यश्चात् दीयताम् मृदङ्गताललितं कर्तव्यं कीर्तनं ततः विजयशब्दं नमःशब्दं शङ्खशब्दं च कारयेत् विप्रभ्य याचकेभ्यश्च वित्तमन्नं च दीयतां यतश्चेत् भवेत् शोधा गीता वाचा पर्याहनि गृहस्थश्चेत् तदा होमः कर्तव्य कर्मशान्तये प्रतिश्लोकं तु जुहुयात् विधिना दशमस्य च पायसंवदसभ्यश्च तिलान्नादिकसंयुतं हदवा हवनं कुर्यात् गायत्र्या सुसमाहितः तन्मयत्वात् पुराणस्य परमस्य च तत्त्वतः होमाशक्तो बुधौ होम्यं तत्फलं सिद्धये नानाचित्रनिरोधात्म न्यूनाधिकदानयोः दोषयोः प्रसमाप्तं च पडे नाम सकर्षकं तेन स्यात् सफलं सर्वं नास्त्यस्मात् अधिकं यतः तादृशब्राह्मणान् पश्यत् भोजयेन मधुपायसैः तस्य सुवर्णं ध्यानं च व्रतपूर्णत्वहेतवे शक्तोपडत्रयमिदं स्वर्णसिंहं विदाय च तत्रास्य वस्तुकं स्थाप्यं लिखितं ललिताक्षरं सम्भुज आवाहनात्यैस्तत्तोपचारैः सदक्षिणं वस्त्रभूषणकन्दलात्यैः पूजिताय यदात्मने आचार्याय सुधीर्दत्त्वा विमुक्तः स्यात् भगवन्तरिः एवं कृते विधानित्यः सर्वपापनिवारणे पठनं स्यात् पुराणन्तः श्रीमद्भागवतं शुभं धर्मकामत्तमोक्षाणं साधनं स्यान्न संशयः कुमारऊचुः यदि ते कथितं सर्वं किं भूयः शोधमिच्छसि श्रीमद्भागवतेनैव मुक्तिकरे स्थिते सुदवाच इत्युक्त्वा ते महात्मानः प्रोचुर्भागवतीं कथां सर्वपापहरां पुण्यं मुक्तिप्रदायिनीं शृण्वतां सर्वबोधानां शब्दाहं नियतात्मनां यथा विधि ततो देवं दुष्टबहुपुरुषोत्तमम् तदन्तिज्ञानवैराग्यभक्तीनां दुष्पृष्टता परा पदारण्यं परमं चाभूत् सर्वबोधमनोहरं नारदस्य कदात्व अभूतसिद्धे स्वीये मनोरथे बहिष्कृत सर्वाङ्गः परमानन्दसम्प्रदः एवं कथां समागम्य नारदो भगवत्प्रियः प्रेमकथया वाचा तानुवाच कृताञ्जलिः नारदवाच धन्य अस्मि अनुगृहीत अस्मि भवद्भिः करुणापरिः अद्य मे भगवान् लब्धः सर्वपापहरो हरिः श्रवणं सर्वधर्मेभ्यः वरं मन्ये दबोधनः वैकुण्ठस्थो यदा कृष्णः श्रवणात्यस्य लप्यते श्रवणं सर्वधर्मेभ्यः वरं मन्ये दबोधनः वैकुण्ठस्थो यदा कृष्णः श्रवणात्यस्य लप्यते सुदवाच एवं प्रभृति वै तत्र नारदे वैष्णवोत्तमे परिभ्रमन् समायतः सुखयोगेश्वरस्तदा तत्राययौ षोडशवार्षिकस्ततः व्यासात्मजो ज्ञानमहाप्तिचन्द्रमाः कदावसाने निजलाभपूर्णः प्रेम्णा पठन् भागवतं शनैः दृष्ट्वा सतस्यः परमोरुतेजसं सत्यसमुत्थाय तदुर्महासनं प्रेत्य सुरशिस्तम् अभूजयत् सुगम सिदा अवदत्त संशृणुता अमलां गिरं श्रीशुकुवाच निगमकल्पतरोर्कलिदं बलं सुगमुखाद अमृतद्रवसंयुतं पिबद भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः धर्मप्रोजितकैतव अत्र परमनिर्मत्सरणं सदां वेद्यं वास्तवम् अत्र वस्तु शिवदं तापत्रय उन्मूलनं श्रीमद्भागवते महामणिकृते किंवा परिरीश्वरः सत्यहृत्य अवरुध्यते अत्र गतिभिः शुश्रूषितक्षणात् श्रीमद्भागवतं पुराणतिलकं यत्वैष्णवाणां दलं यस्मिन् पारमांस्यम् एवम् अमलं ज्ञानं परं गीयते यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यम् आविष्कृतं तच्छृण्वन् प्रपठन् विचारणपरो भक्त्या विमुच्य नरः स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्तेयं रसः आदपिबन्तु सद्भाग्या मामा मुञ्चत कर्हिचित् सुदवाच एवं प्रवाणे सति बादरायणौ अत्य सभयं हरिराविरासत् प्रह्लादबल्गुत्तव पाल्गुणादिभिर्वदः सुरशिस्तम् अभूजयश्च तान् दृष्ट्वा प्रसन्नं हदासने हरिम ते चक्रे कीर्तनम् अकृतस्तदा अवो भुवन्या कमलासनस्थः तत्र कमत्कीर्तन दर्शनाय
प्रहलादस्तालधारी तरलगदितया च उत्तम कांक्षधारी बीनाधारी सुरषि स्वरकुशलतया राहुकर्तार्जुनाभूत इंद्रावदेन मृदंगम जय जय सुकरा कीर्तनिदे कुमारा यत्राग्रे भावभक्ता सरसरचनया व्यासपुत्र बभूव यत्राग्रे भावभक्ता सरसरचनया व्यासपुत्र बभूव अनन्तमत्य त्रिगमेव तत्र भक्त्यादिगानं नडवसुदेजसाम् अलौकिकं कीर्तनं यदतीक्ष्य हरिप्रसन्नाभिः भवचो अप्रवित्तत् मत्वरं भावप्रदात्व गुणत्वं वेद कदा कीर्तनदो अस्मिन् साम्प्रतमे श्रुत्वेदि तद्वाक्यम् अप्रतिप्रसन्नाः प्रेमतचित्ता हरिमुच्यते नखाः कादासु च सर्वभक्तैर्येभिस्त्वया भाव्यमिति प्रयत्नात् मनोरथयं परिपूर्णीयस्तदेति चोक्पान्दरदीयताच्युतः तदानुमत्तश्चरणेषु नारदस्तदा सुखादीनवि तावसंश्च अधप्रहष्टपरिनष्टमोहः सर्वैः प्रीतकथामृतास्ते भक्तिसुताप्तिं सखरक्षिता सा शास्त्रे स्वकीय अभि तथा सुगेन अदो हरिर्बाहवतस्य सेवनात् चित्तं समायादिः वैष्णवानां दारिद्र्यदुःखज्वरदाहितानां मायापिशाचि परिबन्धितानां संसारसिन्धु परिबाधितानां क्षेमाय वै बाहुवदं प्रकज्यते शृणुवाच सुगेनोक्तं कदा राक्ते गोकर्णेन कदा मनः कदा पुनः स्वरशय कदा ब्राह्मिश्चिन्ति मे संशयं त्वमम् सुदवाच आकृष्णनिगमात् 30 वर्षाधिककथे खलु नवमिदनपस्यच्च कथारम्भं सुखाकुरुत् परिशुद्धश्रवणान्त्यच्च खलु वर्षशतत्वयः श्रुत्य सचौ नवम्यं च धेनुज अकथयत् कथां तस्मादपि खलु प्राप्ते 30 वर्षगते सदि ओचिरुज्य शिते पक्षनवम्यं ब्रह्मणसुतः इत्येतत्ते समाख्यातं यत्पृष्टोऽहं त्वया नघ खलु बाहुवती वार्ता भवरोगविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्त्येकहेतुमिह भक्तिविलासकारी सन्दकथानकमिदं पिबदातरेण लोकैः तीर्थपरिशीलनसेवया किं स्वपुरुषमभिवीक्ष्य पाशहस्तं वदति समखिल तस्य कर्णमूले परिहर भगवत्कथासु मत्तानं प्रभुरहम् अन्यनृणां न वैष्णवानाम् आसारे संसारे विषये विशेषाङ्गाहुलदीयः क्षणार्थं क्षेमार्थं पिबत सुखकादातुलसताम् किमर्थं व्यर्थं व्यजितकुपदे कुत्सितगते परिषत् साक्षी यत् श्रवणकथमुक्तिकथने रसप्रवाह संस्थेनः श्रीशुकैर्नेरिता कथा खण्डे सम्पद्यते येन स वैकुण्ठप्रभुर्भवेत् यदि च परमकुख्यं सर्वसिद्धान्तसिद्धं सपदि निगदितं ते शास्त्रपञ्चं विलोक्य जगति सुखकथादो निर्मलं नास्ति किञ्चित् पिब परसुखहेतुर्द्वादशस्कन्धसारम् एवं यः नियमतया शृणोति भक्त्या यश्चैनं कथयति शुद्धवैष्णवाक्रे तौ सम्यक् विधिकरणात् फलं लभेते यादात्यान्न हि भुवने किमपि असाध्यम् इति श्री पद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये श्रवणविधिकथनं नाम 6 अध्यायः समाप्तम् इदं श्रीमद्भागवतमाहात्म्यं हरिः ओं तत्सत् श्री हरिर्नमः शरणं गोपिका जीवनस्मरणं गोविन्द गोविन्द जय जानिकान्तस्मरणं जय जय राम राम सीतापदे षष्ठिपर्याप्य परिपालयन्तां न्यायेन मार्गेण महिमैषः गोब्राह्मणोऽपि सोमस्तनित्यं लोकाः समस्ताः सुखिनः भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावतः करोमि यत् सकलं परस्मै नारायण यदि समर्पयामि सीतापदे राम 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 श्री राम संकीर्तन की जय श्रीमद् भागवत भवन की जय जय जानिकांत जय जय राम राम दौड़ भागवत महात्म्यम पूर्ति अड़िदे श्री बेबिंगेंद्र सद्गुरु महाराज की जय सकल सालमल की जय पूर्ति बंदा राम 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 राम